गजेन्द्रमोक्ष श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय धीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न चतुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिषोग्रे सवितुर्गभस्तयो
निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमस ह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे हरे एवं व्यवसितो बुद्ध्या श्रीभगवान् उवाच मय्यासक्तमनः पार्थ योगं युज्यन्मदाश्रयः असंशयसमग्रं मा यथा याज्ञसिति शृणु ज्ञानं तेऽहं सविज्ञानमिदं वच्छाम्यशेषतः यज्ञात्वा नेह भूयो नज्ञ ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कच्चिद्यत्तति सिद्धये यततामपि सिद्धानां कञ्चिन्मा वेत्ति तत्त्वतः भूमिरापो नलो वायुः खङ्मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्राकृतिरष्टधा अपरेयमितस्तज्ञा प्रकृतिं वृद्धि मे परां जीवभूता महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहङ्कृत्सन्न्यस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जयः मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं ऋषि पुण्यो गन्धः पृथिव्यां च तेजस्यास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां वृद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव शक्तिका भावा राजसास्तामसाश्च ये मत एवेति तान् विद्धि न त्वहं तेषु ते मये त्रिभिर्गुणमये भार्वै रैभिः सर्वमिदं जगत् मोहितं नाभिजातानि मामेभ्यः परमव्ययम् दैवीहोषा गुणमये मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमः मायया पृहतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मा जानः सुकृतिनोऽर्जुनः
आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम्। अस्थितः स हि युक्तात्मा मामेवानुत्तमा गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मा प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामस्तैस्तैर्हृतज्ञानः प्रपद्यन्तेऽन्यदेवतः। तं तं नियमास्थाय प्रकृत्या नियतः स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्राद्धां तामेव विदधात्मयः। स तया श्रद्धया युक्तस्तस्याराधनमीहते। लभते च ततः कामान् मयैव विहितान् हितान्। अन्तवत्तु फलं तेषां तब्धवत्यल्पमेधसां। देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः। परं भावमजानन्तो ममाव्यक्तमनन्तमम्। नाहं प्रकाशः सर्वस्य योगमायासमावृतः। मूढोऽयं नाभिजातानि लोको मामजमव्ययम्। देवाहं समतीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि मां तु वेद न कञ्चनम्। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मा दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यन्ति ये ते ब्रह्मा तद्विदुः कृत्स्नं मध्यात्मं कर्म चाखिलम्। साधिभूताधिदैवं मा साधियज्ञं च ये विदुः। प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भगवद्ज्ञानयोगो नाम सप्तमोऽध्यायः। ओम हरिः। श्री नारायण कवचम। प्रेमीजनों, आज हम आपके सामने भगवान श्री नारायण का कवच प्रस्तुत करने जा रहे हैं, जिसके श्रवण या पठन मात्र से ही मनुष्य के जीवन के कठिन से कठिन कार्य बड़ी सरलता से संपन्न हो जाते हैं। जीवन की समस्त कष्ट व बाधाएं दूर हो जाती हैं और इस श्री नारायण के कवच के प्रभाव से आपका जीवन सुखमय, शांतिमय और धन धान्य से भरपूर हो जाता है। तो आइए हम श्रीमद् भागवत में वर्णित श्री नारायण कवच का पाठ करते हैं। अथ श्री नारायण कवच। राजोवाच यया गुप्त सहस्राक्षः सवाहन रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं। भगवस्तन्ममाख्याहि वर्म नारायणात्मकं। खतः ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते। नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच
धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत् ॐ नमो नारायणायति विपर्ययमथापि वा करं न्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत् वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं मस्त्रमिहुदिक्षि मन्त्रमूर्तिर्भवेदबुधः सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्यातेजस्तपोमूर्तिं मिमं मन्त्रमुदाहरेत् ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतुमर्त्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्याद् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावात् सखो हुताशः गदे सनिस्पर्शन विमुस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढजिदप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि
चर्मं च छन्द्रछायद्विषामन् द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानिनः बुद्धिन्द्रियः मनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं जाहो स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिभिः वृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्चथ क्रतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान् नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं येषां कृपाबलात् धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा स्वधाकार प्रियां नित्यं स्वधा भोजे महायश ते पितरः कृपालुश्च गृहं मे सुखमावहत् कुलदेवतया सार्धं पितरः सर्वदा स्थिताः कुलस्य मङ्गलं कुर्युः सङ्कटं नाशयन्तु ते ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं सदा कुलहितार्थाय पितरः पार्श्वमेव नः आयुः श्रियं च धनं धान्यं प्रजां च ददतां सुखं यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या
रक्षां कुर्वन्तु मे सदा। सर्वपितॄनमस्कृत्य नमोऽस्तु कुलरक्षिणे, तेषां प्रसादमात्रेण सर्वसम्पद् कुले। ॐ पितृभ्यो नमः। गजेन्द्रमोक्ष श्रीशुक उवाच। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि, जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं, पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं, योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमार्ययार्पितं, क्वचिद्विभातं क्वच तत्तिरोहितम्। अविद्यदृक्साक्षभुजं तदीक्षते, स आत्ममूलोऽवतमात् परात् परः। कालेन पञ्चत्वमितेषु कृत्स्नसु, लोकेषु पालेषु च सर्वहेतुषु। तमस्तदासीदगहनं गभीरं, यस्तस्य पारे विविराजते विभुः। न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा नटश्चाकृतिभिर्विचेष्टतो, दूरत्ययानुक्रमणः समावतु। दिग्दृक्षयो यश्च पदं सुमङ्गलं, विमुक्तसङ्गा मुनयः सुसाधवः। चरन्त्यलोकव्रतमं व्रणं वने, भूतात्मभूता सुहृदः समे गतिः। न विद्यते यश्च न जन्म कर्म वा, न नामरूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवाय यः, स्वमायया तान्यनुकालमृच्छते। तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये, अरूपायोरुरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने, नमो गिरां विदुराय मनसश्चेतसामपि। सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता, नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे, निर्विशेषाय साम्याय नमो ज्ञानघनाय च। क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे, पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे, असताक्षाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय, निष्कारणाय भूतकारणाय, सर्वागमान्माय महार्णवाय, नमोपवर्गाय परायणाय। गुणाररिच्छन्न चतुष्णपाय, तच्छोभविस्फुर्जितमानसाय। नैष्कर्म्यभावेन विवर्जितागम, स्वयं प्रकाशाय नमस्करोमि। मादृक्प्रपन्नपशुपाशविमोक्षणाय, मुक्ताय भूरि करुणाय नमो लयाय। स्वांशेन सर्वतनुभृन्नमनसि प्रतीत, प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय। मुक्तात्मभिसृहृदये परिभाविताय, ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तिकामा, भजन्त इष्टागतिमाप्नुवन्ते। किं त्वाशिशोरात्यपि देहमव्ययं, करोतु मे दभ्रदयो विमोक्षणम्। एकान्तिनो तश्च न कञ्चनार्थ, वाञ्छन्ति ये वै भगवत्प्रपन्नः। अत्यद्भुतं तच्चरितं सुमङ्गलं, गायन्त आनन्दसमुद्रमग्नः। तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम्।
अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिषोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमस ह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे हरे एवं व्यवसितो बुद्ध्या श्रीभगवान् उवाच मय्यासक्तमनः पार्थ योगं युज्यन्मदाश्रयः असंशयसमग्रं मा यथा याज्ञसिति शृणु ज्ञानं तेऽहं सविज्ञानमिदं वच्छाम्यशेषतः यज्ञात्वा नेह भूयो न ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कच्चिद्यत्तति सिद्धये यततामपि सिद्धानां कञ्चिन्मा वेत्ति तत्त्वतः भूमिरापो नलो वायुः खङ्मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्राकृतिरष्टधा अपरेयमितस्तज्ञा प्रकृतिं वृद्धि मे परां जीवभूता महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहङ्कृत्सन्न्यस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जयः मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं ऋषि पुण्यो गन्धः पृथिव्यां च तेजस्यास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां वृद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव शक्तिका भावा राजसास्तामसाश्च ये मत एवेति तान् विद्धि न त्वहं तेषु ते मये त्रिभिर्गुणमये भार्वै रैभिः सर्वमिदं जगत् मोहितं नाभिजातानि मामेभ्यः परमव्ययम् दैवीहोषा गुणमये मम माया दुरत्यया मामेव ये प्रपद्यन्ते
मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमः। मायया पृहतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जानः सुकृतिनोऽर्जुनः। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थ महं स च मम प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम्। अस्थितः स हि युक्तात्मा मामेवानुत्तमागतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मा प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामस्तैस्तैर्हृतज्ञानः प्रपद्यन्तेऽन्यदेवतः। तं तं नियमास्थाय प्रकृत्या नियतः स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्राद्धां तामेव विदधात्मयः। स तया श्रद्धया युक्तस्तस्याराधनमीहते। लभते च ततः कामान् मयैव विहितान् हितान्। अन्तवत्तु फलं तेषां स्तब्धवत्यल्पमेधसां। देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः। परं भावमजानन्तो ममाव्यक्तमनन्तमम्। नाहं प्रकाशः सर्वस्य योगमायासमावृतः। मूढोऽयं नाभिजातानि लोको मामजमव्ययम्। देवाहं समतीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि मां तु वेद न कञ्चनम्। इच्छाद्वेषसमुत्थेन द्वन्द्वामोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यन्ति ये ते ब्रह्म तद्विदुः कृत्स्नं मध्यात्मं कर्म चाखिलम्। साधिभूताधिदैवं मा साधियज्ञं च ये विदुः। प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भगवद्ज्ञानयोगो नाम सप्तमोऽध्यायः। ओम हरिः। श्री नारायण कवचम। प्रेमीजनों, आज हम आपके सामने भगवान श्री नारायण का कवच प्रस्तुत करने जा रहे हैं, जिसके श्रवण या पठन मात्र से ही मनुष्य के जीवन के कठिन से कठिन कार्य बड़ी सरलता से संपन्न हो जाते हैं। जीवन की समस्त कष्ट व बाधाएं दूर हो जाती हैं और इस श्री नारायण के कवच के प्रभाव से आपका जीवन सुखमय, शांतिमय और धन धान्य से भरपूर हो जाता है। तो आइए हम श्रीमद् भागवत में वर्णित श्री नारायण कवच का पाठ करते हैं। अथ श्री नारायण कवच। राजोवाच यया गुप्त सहस्राक्षः सवाहन रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं। भगवस्तन्ममाख्याहि वर्म नारायणात्मकं
खतः ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो कारादिनि विन्यसेत्। ॐ नमो नारायणायति विपर्ययमथापि वा करं न्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृद ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत्। वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं मस्त्रम्युदिक्षि मन्त्रमूर्तिर्भवेदबुधः। सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गघ्रे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतुमर्त्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्याद् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहो ग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यप्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावात् सखो हुताशः गदे सनिस्पर्शन विमुस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढजिद प्रियासि
कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चर्मं च छन्द्रछायद्विषामन् द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं जाह्वस मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च कृतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान् नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं येषां कृपाबलात् धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा स्वधाकार प्रियां नित्यं स्वधा भोजी महायश ते पितरः कृपालुश्च गृहं मे सुखमावहत् कुलदेवतया सार्धं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः सङ्कटं नाशयन्तु ते ऋणत्रयविमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं सदा कुलहितार्थाय पितरः पार्श्वमेव नः आयुः श्रियं च धनं धान्यं
प्रजां च ददतां सुखं यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा सर्वपितॄनमस्कृत्य नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः। गजेन्द्रमोक्ष श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात् परात् परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न चतुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणं
एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिषोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे हरे। एवं व्यवसितो बुद्ध्या श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युज्यन्मदाश्रयः असंशयसमग्रं मा यथा याज्ञसिति शृणु ज्ञानं तेऽहं सविज्ञानमिदं वच्छाम्यशेषतः यज्ञात्वा नेह भूयो न्यज्ञ ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कच्चिद्यत्तति सिद्धये यततामपि सिद्धानां कञ्चिन्मा वेत्ति तत्त्वतः भूमिरापो नलो वायुः खङ्मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्राकृतिरष्टधा अपरेयमितस्तज्ज्ञा प्रकृतिं वृद्धि मे परां जीवभूता महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहङ्कृत्सन्न्यस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जयः मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं ऋषि पुण्यो गन्धः पृथिव्यां च तेजस्यास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां वृद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव शक्तिका भावा राजसास्तामसाश्च ये मत एवेति तान् विद्धि न त्वहं तेषु ते मये
त्रिभिर्गुणमये भार्वै रैभिः सर्वमिदं जगत् मोहितं नाभिजातानि मामेभ्यः परमव्ययम् दैवीहोषा गुणमये मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमः मायया पृहतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जानः सुकृतिनोऽर्जुनः आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञाने नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थः महं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमा गतिम् बहूनां जन्मनामन्ते ज्ञानवान् प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामस्तैस्तैर्हृतज्ञानः प्रपद्यन्तेऽन्यदेवतः तं तं नियमास्थाय प्रकृत्या नियतः स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्राद्धां तामेव विदधात्मयः स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तब्धवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्यक्तमनन्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजातानि लोको मामजमव्ययम् देवाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कञ्चनम् इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मा दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यन्ति ये ते ब्रह्म तद्विदुः कृत्स्नं मध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु संस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भगवद्ज्ञानयोगो नाम सप्तमोऽध्यायः। ओम हरिः। श्री नारायण कवचम। प्रेमीजनों, आज हम आपके सामने भगवान श्री नारायण का कवच प्रस्तुत करने जा रहे हैं, जिसके श्रवण या पठन मात्र से ही मनुष्य के जीवन के कठिन से कठिन कार्य बड़ी सरलता से संपन्न हो जाते हैं। जीवन की समस्त कष्ट व बाधाएं दूर हो जाती हैं और इस श्री नारायण के कवच के प्रभाव से आपका जीवन सुखमय, शांतिमय और धन धान्य से भरपूर हो जाता है। तो आइए हम श्रीमद् भागवत में वर्णित श्री नारायण कवच का पाठ करते हैं। अथ श्री नारायण कवच। राजोवाच
यया गुप्तसहस्राक्षः सवाहन रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं कथः ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत्। ॐ नमो नारायणायति विपर्ययमथापि वा करं न्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृद ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत् वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं मस्त्रमिहुदिक्षि मन्त्रमूर्तिर्भवेदबुधः सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतुमर्त्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्याद् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि
भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावत् सखो हुताशः गदेश निष्पर्शन विमुस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढजिदप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चर्मञ्च छन्द्रछायद्विषामन् द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दो मयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं जाह स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीर्भिवृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च कृतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान् नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितं येषां कृपाबलात् धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा स्वधाकार प्रियां नित्यं स्वधा भोजी महायश ते पितरः कृपालुश्च गृहं मे सुखमावहत् कुलदेवतया सार्धं पितरः सर्वदा स्थिताः कुलस्य मङ्गलं कुर्युः सङ्कटं नाशयन्तु ते ऋणत्रयविमोक्षाय
पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं सदा कुलहितार्थाय पितरः पार्श्वमेव नः आयुः श्रियं च धनं धान्यं प्रजां च ददतां सुखं यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा सर्वपितॄनमस्कृत्य नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद्भवेत् कुले। ॐ पितृभ्यो नमः।